अहं रुद्रे विवशुभिश्चरामि अहमादित्यैरुतविश्वदेवै अहं मित्रावरुणवाविभर्मि अहं इन्द्राग्नि अहमश्विनो अहं सोममाहनशं विवर्मि अहं त्वष्ट्यारमुतपुषनं भगम् अहं दधामि द्रविणं भविष्यति शुप्राब्धि यजमानाय शृण्वति अहं राष्ट्री संगमनि वशूनां चिकितुषी प्रथमा यज्ञानां तांगमदेवा बधतु पुरुत्रा भूरिस्थात्रां भुर्यभिषयन्तीं मयाशु अन्नमति यो विपश्यति यप्राणिति ययिं शृणुतोक्तम् अमन्तवो माङत उपष्ठीयन्ति श्रुतिश्रुतश्रुतिवन्ति वदामि अहमेव शयमिदं वदामि जुष्टं देवविरूतमनुषेभिः यं यं कामये तं तमुग्रं कृणोमि तं ब्रह्माणं तमिस्रिं तं सुमेधा अहं रुद्राय धनुरातनोमि ब्रह्मदिशि शरवे हन्तु बाहु अहं जनाय शमदं कृणोमि अहं द्यावा पृथिव्या विवेश अहं शुवे पितरमर्षमूर्धन् मम योनिरप्स्वन्तः समुद्रे ततो वितिष्ठे भुवनानुभिश्यो तामुद्यां वरमणोपस्पृशामि अहमेव बात इव प्रभम्यारभमाणा भुवनानि विश्वा परदेवा परयेना पृथिव्यै तावती महिना बभूव। ॐ तत्सत्। जय त्वं देवी चामुण्डी जय भूतापहारिणी जय सर्वगती देवी कालरात्रि नमस्तुते जयन्ती मंगला काली भद्रकाली कपालिनी दुर्गा शिवा क्षमा धात्री स्वाहा स्वधा नमस्तुते मधुकैटभविध्वंसी विधात्री वरदे नमः रूपं देहि जयं देहि यशो देहि दिशो जहि महिषासुरनिर्नाशि भक्तानां सुखदे नमः रूपं देहि जयं देहि यशो देहि दिशो जहि धम्रनेत्रवधे देवी धर्मकामार्थदायिनी रूपं देहि जयं देहि यशो देहि दिशो जहि रक्तबीजवधे देवी चण्डमुण्डविनाशिनी रूपं देहि जयं देहि यशो देहि दिशो जहि निशुम्भ शुम्भ निर्नाशि त्रैलोक्यशुभदे नमः रूपं देहि जयं देहि
यशो देहि दिशो जहि वन्दिताग्नियुगे देवी सर्वसौभाग्यदायिनी रूपं देहि जयं देहि यशो देहि दिशो जहि अचिन्तरूपचरिते सर्वशत्रुविनाशिनी रूपं देहि जयं देहि यशो देहि दिशो जहि नतिभ्यः सर्वदा भक्ता चापर्णे दुरितापहे रूपं देहि जयं देहि यशो देहि दिशो जहि स्तुवद्भो भक्तिपुष्पं त्वां चण्डिके व्यधिनाशिनी रूपं देहि जयं देहि यशो देहि दिशो जहि चण्डिके सततं युद्धे जयन्ती पापनाशिनी रूपं देहि जयं देहि यशो देहि दिशो जहि देहि सौभाग्यमारोग्यं देहि देवि परमसुखं रूपं देहि जयं देहि यशो देहि दिशो जहि विदेहि देवि कल्याणं विदेहि विपुलां श्रियं रूपं देहि जयं देहि यशो देहि दिशो जहि विदेहि दिशतां नाशं विदेहि बलमुच्चकै रूपं देहि जयं देहि यशो देहि दिशो जहि शुरासुरशिरोरत्न निगृष्टचरणाम्बुजे रूपं देहि जयं देहि यशो देहि दिशो जहि विद्यावन्तं यशस्वन्तं लक्ष्मीवन्तं च मां कुरु रूपं देहि जयं देहि यशो देहि दिशो जहि देवी प्रचण्ड दोर्दण्ड दैत्यदर्पनिषूदिनी रूपं देहि जयं देहि यशो देहि दिशो जहि प्रचण्ड दैत्यदर्पगणे चण्डिके प्रणताय मे रूपं देहि जयं देहि यशो देहि दिशो जहि चतुर्भुज चतुर्वक्त्र संस्तुते परमेश्वरी रूपं देहि जयं देहि यशो देहि दिशो जहि कृष्णेन संस्तुते देवी शश्वतभक्ता सदाम्बिके रूपं देहि जयं देहि यशो देहि दिशो जहि हिमाचलसुतानाथ संस्तुते परमेश्वरी रूपं देहि जयं देहि यशो देहि दिशो जहि इन्द्राणिपतिशतभाव पूजिते परमेश्वरी रूपं देहि जयं देहि यशो देहि दिशो जहि देवी भक्तजनद्याम दत्यानन्ददयम्बिके रूपं देहि जयं देहि यशो देहि दिशो जहि भर्यां मनरमां देहि मनोवृत्तनुसारिणीं रूपं देहि जयं देहि यशो देहि दिशो जहि तारिणी दुर्गसंसार सागरस्याचलद्भवे रूपं देहि जयं देहि यशो देहि दिशो जहि ईदं स्तोत्रं पठित्वात् महास्तोत्रं पठिन्नर सप्तशतीं समराध्य वरमापनति दुर्लभम्।
ॐ नमः चण्डिकायै। ऋषिवाच देवासुरमबुधयुक्तं पूर्णमब्धशतं पुरा महिषीसुराणामधीपे देवानां च पुरन्दरे तत्राशूरैर्महाविरजै देवसैन्यं पराजितं जित्वा च सकलान् देवान् इन्द्रभुवनमहिषासुरः ततः पराजिता देवा पद्मयोनिं प्रजापतिं पुरस्कृत्य पतास्तत्र यत्रीश गरुडध्वजो यथा वृत्तं तयोस्तद्वत् महिषासुरचेष्टितं त्रिदशा कथयामाशु देवाविभवविस्तरं सूर्येन्द्रगणनीलेन्दूनां यमस्य वरुणस्य च अन्येषां चाधिकारान् स्वयमेवाधितिष्ठति स्वर्गा निराकृताः सर्वे तेन देवगणा भुवि विचरन्ति यथा मर्ता महिषेन दुरात्मना एतत् वः कथितं सर्वम् अमरारिविचेष्टितं शरणं च प्रपन्याः स्मो वदस्तस्य विचिन्तताम् इत्थं निशं देवानां वचांसि मधुसूदनः चकार कोपं शम्भुश्च भ्रुकुटिकुटिलाननौ ततोऽतिकोपपूर्णस्य चकृणो वदनात् ततः निश्चक्राम महत्तेजो ब्रह्मणः शङ्करस्य च अन्येषां चैव देवानां शक्रादीनां शरीरतः निर्गतं सुमहत्तेजस्तच्चैकं समगच्छत अतीव तेजसकूटं ज्वलन्तमिव पर्वतं ददृशुस्ते शूरास्तत्र यालाभक्तदिगन्तरम् अतुलं तत्तेजः सर्वदेव शरीरजम् एकस्तं तद्भुन्यादि व्याप्तलोकत्रयं दिशा यद्भुञ्चां भवं तेजस्तेनाजायत तन्मुखं यं मेन चाभवन केशा बाहवो विष्णुतेजसा शम्मेन स्तनयोर्युग्मं मद्दं चैन्द्रेण चाभवत् वारुणेन च जङ्घोरु नितम्बस्तेजसा भुवः ब्रह्मणस्तेजसा पादौ तदङ्गुलर्कतेजसा वसुनां च कराङ्गुल्यः कुबेरेण च नासिका तस्यास्तु दन्तः सम्भूता प्राजापत्येन तेजसा नयनत्रियतं यज्ञे तथा पावकतेजसा भ्रुवौ च सन्दयस्तेजः श्रवणावनिलस्य च अन्येषां चैव देवानां सम्भवस्तेजसां शिवा ततः समस्तदेवानां तेजराशिसमुद्भवां तां विलक्कमुदं पाप अमरा महिषार्दिता शूलं शूलाद्विनिकृष्य ददौ तस्यै पिनाकधृक् चक्रं च दत्तवान् कृष्णः समुत्पाद्य सचक्रतः शङ्खं च वरुणशक्तिं ददौ तस्यै हुताशनः मारुतो दत्तवांश्चापं बाणपूर्णे तथेषुधि वज्रमिड्य समुत्पाद्य कुशिलादमराधिपः ददौ तस्यै सहस्राक्षो घण्टामैरवदाद् गजात् कालदण्डायमो दण्डं
पाशुञ्चाम्बपतिर्ददौ प्रजापतिचक्षमालां ददौ ब्रह्माकमण्डलं समस्तरोमकूपेषु नीजरश्मिन् दिवाकरः कालञ्च दत्तवान् खड्गं दश्याचरमच निर्मलं हृदश्चामलं हार भजरे च तथाम्बरे चूडामणिं तथा दिव्यं कुण्डले कटकानि च अर्धचन्द्रं तथा शुभ्रं केयूरान् शर्वबाहुषु नूपुरौ विमलौ तद्वत् ग्रैवेयकं मनुत्तमम् अङ्गुलीयकरत्न्यानि समस्ताशङ्गुलीषु च विश्वकर्मा ददौ तस्यै परशुञ्चाति निर्मलम् अस्त्राण्यनेकरूपाणि तथा वेदं च दंशनम् अम्लान् पङ्कजाङ्गमालां शिरशूरसि चापराम् अदधज्जलधिस्तस्यै पङ्कजं चातिशोभनम् हिमवान् वाहनं सिंहं रत्नानि विविधानि च ददावशुन्नं शूरया पानपात्रं धनाधिपः शेषश्च सर्वनागेषु महामुनिविभूषितं नागहारं ददौ तस्यै धत्ते च पृथिवीमिमाम् अन्नैरपि शूरैर्देवी भूषणैरायुधैस्तथा सम्मानिता नानदुच्चैः षट्हर्षं मुहुर्मुहुः तस्यानादेन घोरेण कृष्मणा पुरितं नभः अमायतातिमहता प्रतिशब्दमहानभूत् चक्षुः सकलालोका समुद्राश्च च कम्पिरे चचाल वसुधा चेलु सकलाश्च महीधरा जयेति देवाश्च मुदा तामुच्चुः सिंहवाहिनीं तुष्टुभुर्मुनयश्चैनां भक्तिनम्रात्ममूर्तयः दृष्ट्वा समस्तं शङ्खुबुधं त्रैलोक्यं ममरारयः सैन्यदाखिलसैन्यास्ते समुत्तस्तुरुदायुधा आह किमे दधीति क्रोधाधाभस्य महिषासुरः अभ्यधावत्तं शब्दम् अशिशैरसुरैर्वृतः सा ददर्शु ततो देवीं व्याप्तलोकत्रयं दिशा पादाक्रान्तनतभुवं किरीटलिखिताम्बरां स्खोभिताशेषपातालां धनुजानि शनेन तां दिशभुजसहस्रेण समन्ताद्व्यप्संस्थितां ततः प्रववृते युद्धं तया दिव्यासुरद्दिशां शस्त्रास्त्रैर्बहुधा मुक्तैरादिपीतदिगन्तरं महिषासुरसेनानि चक्षुरक्कमहासुर जुजुधे चामराश्चन्नै चतुष्रङ्गबलान्वितः रथनामयुतैः शरभिः हृद्ग्राह्यमहासुरः अयुद्धतायुतानां च सहस्रेण महाहनु पञ्चाशद्विंशनियुधैः अशिलो महासुरः अयुतानां शतैः शरभिः बाष्कलो जुजुधे रणे गजबाजिसहस्रौ घैरनेकैः परिवारितः मृतो रथानां कट्या च युद्धे तस्मिन् युध्यत विरालक्षयुतानां च पञ्चाशद्रथायुधे जुजुधे संयुगे तत्र रथानां परिवारितः अन्ये च तदायुतशो रथनागहयवृता युयुधे संयुगे दिव्या सह तत्र महासुराः कोटिकोटिसहस्रैस्तु
रथानां दन्तिनां तथा हयानां च वृतो युद्धि तत्राह्वनमहिषासुरः तोमरैर्विन्दिपालैश्च शक्तिभिर्मुशलैस्तथा युधो संयुगे दिव्या खड्गैः परशुपट्टिशैः केचिच्च चिक्षिपुः शक्ति केचिदिपाशांस्तथा परे देवीं खड्गप्रहारैस्तु एतां हन्तुं प्रचक्रमु शापि देवी ततस्त्यानि शस्त्रान्नस्त्राणि चण्डिका लीलवैव प्रचिच्छेद निजशस्त्रास्त्रवर्षिणि अनायस्तानना देवी स्तूयमानासुरर्षिभिः मुमोचासुरदेहेषु शस्त्रान्नस्त्राणि चण्डिका सोऽपि क्रुद्धो धुत्सटो दिव्या वाहनकेशरी चचारासुरसैन्येषु वनिष्यी बहुताशनः निःशासानमुचेयांश्च युद्धमाना रनिम्बिका तैव सद्यः सम्भूता गणाः शतसहस्रशः ऋषिभिः विण्डिपालाशिपट्टिशैः नाशयन्तशुरगणान् देवी शक्तूपबृंहृता अवादयन्त पटहान् गणाः शङ्खांस्तथा परे मृदङ्गांश्च तथैवान्ये दशमीं युद्धमहोत्सवे ततो देवी त्रिशूलेन गदया शक्तिवृष्टिभिः खड्गादिभिश्च शतशो निजघानमहासुरान् पातयामास चैवन्यान् घण्टाश्वनविमोहितान् असुरान् भुवि पाशेन बध्याचन्यान् कर्षयत् केचिद्विधा कृतास्तिक्नैः खड्गपातैस्तथा परे विपथिता निपातेन गदया भुवि शेरते विमुच्य केचिरुधिरं मुशलेन भृशं हता केचिन्निपातिता भूमौ भिन्याः शूलेन वक्षसि निरन्तराः शरौघेन कृताः केचिद्रणाजिरे सेनानुकारिणः प्राणान् मुमुचुस्ति दशार्दनः केषांश्चिद् बाहवश्चिन्ना छिन्नग्रीवास्तथा परे शिरांसि पितुरन्येषाम् अन्यमध्ये विदारितः विश्चिन्नजङ्घास्तपरे पेतुर्व्याङ्महासुराः एकबाह्वक्षिचरणां केचिद्दिव्यादिधा कृता छिन्नेऽपि चन्ने शिरसि पतिताः पुनरुत्थिता कबन्ध्यायुजुर्धुर्दिव्या गृहीतपरमायुधा नन्दितुश्चाप्सरी तत्र युद्धे तुर्जलयाश्रितः कबन्ध्या छिन्नशिरस खड्गशक्तिष्टिपानयः तिष्ठ तिष्ठेति भाषन्तो देवी मन्यमहासुरः पातितैरथनागाश्चैरशूरश्चैव सुन्दरा अगम्याशा भवत्तत्र यत्राहुत्समहारणः शनितौघा महानद्य शब्दस्तत्र विशुश्रुव मध्ये चासुरसैन्यश्च वारणासुरवादिनां स्खनेन तद्महासैन्यम् असुराणां तथाम्बिका निन्नेष्कयं यथा वह्नि तृणदारुमहाचयं शतसिंहो महानाद मत्स्यन् धृतकेशरः शरीरेभ्यो मरारीणाम् अर्जुनीव विचिन्नति दिव्या गणैश्च तैस्तत्र कृतं युद्धं तथासुरै यथैषां चतुर्शूर्देवा पुष्पवृष्टिमुचो दिवि
ऋषिवाच निहन्यमानं तत्सैन्यम् अवलक्ष्य महासुरः सेनानि चिक्षुरः कोपात् ययो युद्धं मथाम्बिकां सा देवीं शरवर्षेण बवर्ष समरेश्वरः यथा मेरुगीरिः सिंहं तोयवर्षेण तोयदः तस्य छित्त्वा तत् देवी लीलैव शरत्करान् जघानतुर्गान् बाणैर्यन्तारञ्चैव वादिनां चिच्छेद च धनुष्शब्दो ददञ्चातिसमुच्छितं बिभ्याद चैव गात्रेषु छिन्नधन्यानमाशुगै सछिन्नधन्नाविरथो हताशो हतसारथि अभ्यधावत्तां देवीं खड्गचर्मधरोऽसुरः सिंहमाहत्य खड्गेन तीक्ष्णधारेण मूर्धनि आजघान भुजशब्दे देवीमपतिवेगवान् तस्याः खड्गो भुजं प्राप्य पालनिपनन्दन ततो जग्राह शूलं कोपादारुणलोचनः तिष्ठेव च ततस्तस्तु भद्रकल्याणमहासुरः यज्ज्वल्यमानं तेजोभिः रविबिम्बं विवाम्बरात् दृष्ट्वा तदापदच्छूलं देवी शूलममुञ्चत तच्छूलं शतधातेन नीतं स च महासुरः हते तस्मिन् महावीर्ये महिषस्य चमूपतौ आजगाम गजारूढः श्यामरस्त्रीदशार्दनः सोऽपि शक्तिं मुमुचात दिव्यास्तामम्बिकाधृतं हुङ्कराभिहतां भूमौ पातयामाश निष्प्रभां भगनां शक्तिं निपतितां दृष्ट्वा क्रोधसमन्वितः चिक्षेप चामरः शूलं बाणैस्तदपि साचिन्यत् ततः सिंहसमुत्पत्त गजकुम्भान्तरस्थितः बाहुयुद्धेन जुयुधे तेनोच्चैस्त्रिदशारिणा युध्यमानौस्ततस्थौ तु तस्मान्नागदमहिं गतो जुजुरातिथि संरबधौ प्रहारैरतिदारुणैः ततो वेगात् खमुत्पत्त निपत्तच्च मृगारिणां करप्रहारेण शिरश्चामरश्च पृथक् कृतम् उदग्रश्च रणे दिव्या शीलावृक्षादिविरहतः दन्तमुष्टितलश्चैव करालश्च निपातितः देवी क्रुद्ध्या गदापातैश्चूर्णयामाश च धतं बाष्कलं भिन्निपालेन बाणैस्तम्भ्रं तथान्धकम् उग्राश्यम् उग्रवीर्यं च तथैव च महाहनं त्रिनेत्रा च त्रिशूलेन जघान परमेश्वरी विरालशासिना कायात् पातयामाश वैशिरः दुर्धरं दुर्मुखं चौभौ शरैर्निन्नेजमस्खमम् एवं संस्क्रियमाणे तु ससैन्ये महिषासुरः माहिषेन स्वरूपेण त्रासयामास तान् गणान् कांश्चित्तुण्डप्रहारेण क्षूरस्केपैस्तथा परान् लाङ्गलतारितांश्चन्यान् सिंहभ्यां च विदारितान् वेगेन कांश्चित् परान् नादेन भ्रमणेन च निःश्वासप्रवणेनान्यान् पातयामाश भूतले निपात्तप्रमथानीकम् अभ्यधावत शोषुरः सिंहं हन्तुं महादेव्या कोपं चक्रिततुम्बिका सोऽपि कोपान् महावीर्यः स्फुरस्खुन्नमहीतल सिंहाभ्यां पर्वतानुच्चां चिष्केप च ननाद च वेगभ्रमणभिक्षुण्यात् महीतस्य वशीर्यत लाङ्गुलिनाहतश्चावधि प्लावयामास सर्वतः तत्सिंहविभिन्याश्च खण्डखण्डं यजुर्घना
श्वासानिलास्तः शतशो निपेत्तुनभशश्चलात् इति क्रोधशमज्ञातम् आपत्यन्तं महाशुरं दृष्ट्वा सा चण्डिका कोपं तदवधाय तदाकरोत् सा क्षिप्त्वा तस्य वैपाशं तं बबन्ध महाशुरं तत्याजमाहिषं रूपं शोभिबद्ध महामृधे ततः सिंहो भवत शब्दो यावत्तस्याम्बिका शिरः छीनत्ति तावत् पुरुष खड्गपाणिरदृश्यत तत एवाशु पुरुषं देवि चिच्छेदशायकै तं खड्गचर्मनाशार्धं ततः शोभनमहागजः करेण च महासिंहं तं च कर्षगजर्जच कर्यतस्तु करं देवी खड्गेन निरकृन्तत ततो महाशुरो भूयो माहिषं वपुरास्थितः तथैव क्षोभयामास त्रैलोक्यं सचराचरं ततः क्रुद्धा जगन्माता चण्डिका पानमुत्तमं पपो पुनः पुनश्चैव जहासारुणलोचना ननर्दचाशुरक्षोऽपि बलवीर्यमदुद्धत विशानाभ्यां च चिष्केप चण्डिकां प्रतिभूधरान् सा च तान् प्रहितांस्तेन शूर्णयन्ति शरत्करै उवाच त्वं मदद्भूत मुखरागाकुलास्खरं दिव्युवाच गर्ज गर्ज खनं मूढ मधुजावत् पिबाम्यहं मया त्वयि हतित्रैव गर्जिषन्ताशु देवताः ऋषिवाच एवमुक्त्या समुत्पत्त सारूढा तं महाशुरं पादिनाक्रम्य कण्ठे च शूलेनैनमतारयत् ततः सोऽपिपदाक्रान्त स्तया निजमुखात् ततः अर्धनिष्क्रान्त एवासीत् दिव्या वीर्येण संवृतः अर्धनिष्क्रान्त एवाशु युध्यमानो महाशुरः तया महाशिना दिव्या शिरश्छित्त्वा निपातितः ततो कृतं शरवं दैत्यसैन्यं ननाशतत् प्रहसन् च परं जग्मुः सकला देवतागणाः दृष्टवुस्तां शुरा देवीं सह दिव्यैर्महर्षिभिः योगगन्धर्वपतयो नन्दितुश्चाप्सरो गणाः ऋषिवाच शक्रादय शूरगणा निहतीति विरजि तस्मिन् दुरात्मनि शुरारिबली च दिव्या तां तुष्टव प्रणति नम्र शिरोधरांशा वाग्भिः प्रहर्ष पुलकदगमचारुधीहा दिव्यायया तदमीदं जगतात्मशक्त्या निःशेषदेवगणशक्तिसमूहमुक्ता तामम्बिकामखिलदेवमहर्षिपूज्यां भक्ता नताश्म विदधातु शुभानिशान यस्या प्रभाममतुलं भगवानन्तो ब्रह्माहरश्च नहि वक्तुमलं बलं च सा चण्डिकाखिलजगत्परिपालनाय नाशाय चासुरभयस्य मतिं करोतु या श्री स्वयं सुकृतिनां भवनेशमलक्ष्मी पापात्मनां कृतधियां हृदयेषु बुद्धि श्रद्धा शतां कुलजनप्रभवस्य लज्जा
तां त्वां नथा स्म परिपालय देवि विश्वम् किं वर्णयाम तव रूपमचिन्तमेतत् किञ्चातिबिरजम् अशिरखयकारि भूरि किञ्चाबहेषु चरितानि तवानि यानि सर्वेषु दिव्यशुरदिवगणादिकेषु हेतुः समस्तजगतां त्रिगुणापि दोषे णगायसे हरिहरादिभिरप्यपारा सर्वाश्रयाखिलमिदं जगदंशभूतमव्याकृता हि परमा प्रकृतिस्तमद्या यस्या समस्तसुरता समुदीरणेन तृप्तिं प्रयाति सकलेषु मखेषु देवी स्वाहा शिवै पीतृगणस्य च तृप्तिरेतुरुच्चार्यसि त्वमत एव जनैः सदा च या मुक्तिर्हेतुर्विचिन्तमहाव्रता हव्यस्य शून्यतेन्द्रियतत्तसारैः मोक्षार्थविर्मुनिभिरस्तसमस्तदोषैः विद्याशिषा भगवती परमा हि देवी शब्दात्मिका शुभमलर्जजुषां निधान मुद्गीतमम्म पदपाठवतां च शम्यां देवी त्रयी भगवती भवभावनाय भक्त्या च सर्वजगतां परमार्तिहन्त्री मेधासि देवी विदिताखिलशास्त्रसारा दुर्गासि दुर्गभवसागरनौरसंगा स्त्री कैटभारि हृदयैककृताधिवासा गौरी त्वमेव शशिमौलिकृतप्रतिष्ठा ईषदसहासममलं परिपूर्णचन्द्रबिम्बानुकारिकनकोत्तमकान्तिकन्तम् अत्यद्भुतं प्रहितमाप्तरुषा तथापि वक्त्रं विलक्कसहसा महिषासुरेण दृष्ट्वा तु देवि कुपितं भ्रुकुटीकराल मुद्गच्छशाङ्कसदृशच्छवियन्यसद्यः प्राणान् महिषस्तदतीव चित्रं कैर्जीरवते हि कुपितान्तकदर्शनेन देवी प्रसीद परमा भवती भवाय शब्दो विनाशयसि कुपवती कुलानि विज्ञातमेतत् अधुनैव यदस्तमेतत् नीतं बलं सुविपुलं महिषासुरस्य ते सम्मता जनपदेषु धनानि तेषां यशांसि न च सीदति धर्मवर्ग्य धन्यास्त एव निमितात्मजभित्तदारा यस्यां सदाभ्युदयदा भवति प्रसन्ना धर्माणि देवी सकलानि सदैव कर्म्यान्नत्तादृतः प्रतिदिनं सुकृती करोति स्वर्गं प्रयाति च तत् भवति प्रसादा लोकत्रयेऽपि फलदाननु देवि तेन दुर्गे स्मिता हरसि भीतिमशेषयन्तो स्वस्तै स्मृता मतिमतीव शुभां ददासि दारिद्र्यदुःखभयहारिणि का तदन्या सर्वोपकार करणाय सदारदचित्ता एभिर्हेतुः जगदुपैति सुखं तथैति कुर्वन्तु नाम नरकाय चिराय पापं संग्राममृत्युमधिगम्यं प्रयान्तु मत्तीति न महितान् विनिहंसि देवि दृष्ट्वैव किन्न भवति प्रकरोति भस्म
शर्वासुरान् ऋषु यत् प्रहिणोषि शस्त्रं लोकान् प्रयान्तु रिपवोऽपि शस्त्रपूता इत्थं मतिर्भवति तेष्वपितेति साधि खड्गप्रभानिकरविस्फुरणैस्तथोग्रै शूलाग्रकान्तिनिबहेन दिश्योऽसुराणां यन्यागता विलयमंशमदिन्दुखण्ड योग्याननं तव विलकयतां तदेतत् दुर्वित्तवित्तशमनं तव देवि शीलं रूपं तथैतद्विचिन्तमतुल्यमन्नै विरजं च हन्ति हृतदेव पराक्रमाणां वैरिष्यपि प्रकटितैव तया तयेत्यं केन पमा भवतु तेष्य पराक्रमस्य रूपं च शत्रुभयकारजतिहारिकुत्र चित्ते कृपा शमरनिष्ठुरता च दृष्ट्वा तज्जीव देवी वरदे भुवनत्रयीति त्रैलोक्यमेतदखिलं रिपुनाशनेन त्रातं तया शमरमर्दनितेऽपि हत्वा नीतादिवं रिपुगणाभयमप्यपास्तमस्म्यागमन्मदशुरारिभवं नमस्ते शूलेन पाहि न देवी पाहि खड्गेन चाम्बिके घञ्चाश्वनेन न पाहि चापद्यानिश्वनेन च प्राच्यां रक्ष प्रतीच्यां च चण्डिके रक्ष दक्षिणे धर्मनेनात्मशूलस्य उत्तरस्यां तथेश्वरि शम्यानि यानि रूपाणि त्रैलोक्ये विचरन्ति ते यानि तच्चन्नघोराणि तैरक्षास्मानस्तथा भुवं खड्गशूलगदादीनि यानि चस्त्राणि ते अम्बिके करपल्लवसङ्गीनि तैरस्मान् रक्ष सर्वतः ऋषिवाच एवं स्तुतासुरैर्दिव्यै कुसुमैर्नन्दनदभवै अर्चिता जगतां धात्री तथा गन्धानुलेपनै भक्ता समस्तै त्रिदशै दिव्यै धूपै सुधुपिता प्राह प्रसादसुमुखी समस्तान् प्रणतान् सुरान् दिव्युवाच म्रियतां त्रिदशा सर्वे यदशमत्तो विवाञ्छितं ददाम्यहमतिप्रीत्या स्तवैरेभिः सुपूजिता देवावुचु भगवत्या कृतं सर्वं न किञ्चिदवशिष्यति ययदं निहतः शत्रुः अस्माकं महिषासुरः यदि वापि वरो देय तयास्माकं महेश्वरी संस्मृता त्वं नो हिंसिता परमापदः यश्च मर्तस्तवैरेवि स्वां तस्यत्तमलानने तस्य वित्तर्धीर्विविधै धनधारादिसम्पदां वृद्धयेष्मत्प्रसन्या त्वं भविथा सर्वदाम्बिके ऋषिवाच इति प्रसादिता दिव्यै जगतोऽर्थे तथात्मनः तथैर्तुक्त्वा भद्रकाली बभुवान्तर्हिता नृप इत्येतत्कथितं भूप शम्भुथा स्यायथा पुरा देवी देवशरीरेभ्यो जगत्त्रयहितैषिणी पुनश्च गौरीदेहा सा सदद्भूता यथा भवत् वधाय दुष्टदैत्यानां तथा शुम्भनिशुम्भयोः रक्षाणां च लोकानां देवानामुपकारिणी तच्छृणुष्य मयाख्यातं
यथावत् कथयामि ते। दुर्गां शिवां शान्तिकरीं ब्रह्माणि ब्रह्मणप्रियां सर्वलोकप्रणेतिं च प्रणमामि सदा शिवां। मङ्गलां शोभनां शुद्धां निष्कलां परमां कलां विश्वेश्वरीं विश्वमातां चण्डिकां प्रणमाम्यहम्। सर्वदेवमयीं देवीं सर्वरोगभयापहां ब्रह्मेश विष्णुनमितां प्रणमामि सदा शिवां। बिन्दस्तां बिन्दनिलयां दिव्यस्थाननिवासिनीं योगिनीं योगमातां च चण्डिकां प्रणमाम्यहम्। ईशानमातरं देवी ईश्वरीमीश्वरप्रियां प्रणतोऽस्मि सदा दुर्गां संसारार्णवतारिणीम्। यैदं पठति स्तोत्रं शृणुयादपि यो नरः समुक्तः सर्वपापेभ्यः मुदते दुर्गया सह। ॐ महिषगणि महामाये चामुण्डे मुण्डमालिनी आयुरारोग्यविजयं देहि देवी नमस्तुते। सर्वमङ्गलमङ्गल्ये शिवे सर्वार्थसाधिके भूमे ब्रह्माणि कौमारि विश्वरूपे प्रसीद मे। रुद्रचण्डे प्रचण्ड्यासि प्रचण्डगणनाशिनी रक्ष मां सर्वतो देवी विश्वेश्वरी नमस्तुते। दुर्गोत्तारिणी दुर्गे त्वं सर्वाशुभविनाशिनी धर्मार्थकाममोक्षाय नित्यं मे वरदा भव। दुर्गे दुर्गे महाभागे त्राहि मां शङ्करप्रिये महिषास्मृगमदोन्मत्ते प्रणतोऽस्मि प्रसीद मे। हर पापं हर क्लेशं हर शोकं हराशुभं हर रोगं हर क्षोभं हर देवी हर प्रिये। काली काली महाकाली कालिके कालरात्रिके धर्मार्थ काम संपत्तिं देहि देवी नमस्तुते।
महिषगनिमहामाये चामुण्डे मुण्डमालिनी आयुरारोग्यविजयं देहि देवी नमस्तुते। धन्योऽहं कृतकृतोऽहं सकलं जीवितं मम आगतासि यतो दुर्गे माहेश्वरी मदाश्रमम्। अर्घं पुष्पं च नैवेद्यं माल्यं मलयवासिनी गृहान् वरदे देवी कल्याणं कुरु मे सदा। मन्त्रहीनं क्रियाहीनं भक्तिहीनं सुरेश्वरी यत्पूजितं मया देवी परिपूर्णं तदस्तु मे। कायेन मनसा वाचा कर्मणा यत् कृतं मया तत्सर्वं परिपूर्णं मे त्वत्प्रसादात् सुरेश्वरी।